ॐ हनुमते नमः। ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात्। ॐ हनुमते ह्रीं फट् स्वाहा। हे पवनसुत त्वमेव आगच्छ मम द्वारम्। तव छायायां तमनाशयतु सर्वदुःखाक्षिणोतु। गदाधर वीर तेजस्विनं दुष्टान् विनाशय स्वयं। यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु। अहं त्वद्दासः शरणागतः करुणया मां रक्षस्व सर्वदा। ॐ हनुमते नमः। ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात्। ॐ हनुमते ह्रीं फट् स्वाहा। हे पवनसुत त्वमेव आगच्छ मम द्वारम्। तव छायायां तमनाशयतु सर्वदुःखाक्षिणोतु। गदाधर वीर तेजस्विनं दुष्टान् विनाशय स्वयं। यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु। अहं त्वद्दासः शरणागतः करुणया मां रक्षस्व सर्वदा। ॐ हनुमते नमः। ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात्। ॐ हनुमते ह्रीं फट् स्वाहा। हे पवनसुत त्वमेव आगच्छ मम द्वारम्। तव छायायां तमनाशयतु सर्वदुःखाक्षिणोतु। गदाधर वीर तेजस्विनं दुष्टान् विनाशय स्वयं। यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु। अहं त्वद्दासः शरणागतः करुणया मां रक्षस्व सर्वदा। ॐ हनुमते नमः। ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात्। हम हनुमते ह्रीं फट् स्वाहा। हे पवनसुत त्वमेव आगच्छ मम द्वारम्। तव छायायां तमनाशयतु सर्वदुःखाक्षिणोतु। गदाधर वीर तेजस्विनं दुष्टान् विनाशय स्वयं।
स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु अहं त्वद्दासः शरणागतः करुणया मां रक्षस्व सर्वदा ॐ हनुमते नमः ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात् ॐ हनुमते ह्रीं फट् स्वाहा हे पवनसुत त्वमेवागच्छ मम द्वारम् तव छायायां तमनाशयतु सर्वदुःखाच्छिनोतु गदाधर वीर तेजस्विन्तं दुष्टान् विनाशय स्वयं यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु अहं त्वद्दासः शरणागतः करुणया मां रक्षस्व सर्वदा ॐ हनुमते नमः ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात् ॐ हनुमते ह्रीं फट् स्वाहा हे पवनसुत त्वमेवागच्छ मम द्वारम् तव छायायां तमनाशयतु सर्वदुःखाक्षिणोतु गदाधर वीर तेजस्विन्तं दुष्टान् विनाशय स्वयं यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु अहं त्वद्दासः शरणागतः करुणया मां रक्षस्व सर्वदा ॐ हनुमते नमः ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात् हम हनुमते ह्रीं फट् स्वाहा हे पवनसुत त्वमेवागच्छ मम द्वारम् तव छायायां तमनाशयतु सर्वदुःखाक्षिणोतु गदाधर वीर तेजस्विन्तं दुष्टान् विनाशय स्वयं यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु अहं त्वद्दासः शरणागतः करुणया मां रक्षस्व सर्वदा ॐ हनुमते नमः ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात् ॐ हनुमते ह्रीं फट् स्वाहा हे पवनसुत त्वमेवागच्छ मम द्वारम् तव
पवनसुत त्वमेवागच्छ मम द्वारम् तव छायायां तमनाशयतु सर्वदुःखाक्षिणोतु गदाधर वीर तेजस्विन्पं दुष्टान् विनाशय स्वयं यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु अहं त्वद्दासः शरणागतः करुणया मां रक्षस्व सर्वदा ॐ हनुमते नमः ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायु प्रचोदयात् हम हनुमते ऐं फट् स्वाहा हे पवनसुत त्वमेवागच्छ मम द्वारम् तव छायायां तमनाशयतु सर्वदुःखाक्षिणोतु गदाधर वीर तेजस्विन्तं दुष्टान् विनाशय स्वयं यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु अहं त्वद्दासः शरणागतः करुणया मां रक्षस्व सर्वदा ॐ हनुमते नमः ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायु प्रचोदयात् ॐ हनुमते ऐं फट् स्वाहा हे पवनसुत त्वमेवागच्छ मम द्वारम् तव छायायां तमनाशयतु सर्वदुःखाक्षिणोतु गदाधर वीर तेजस्विन्तं दुष्टान् विनाशय स्वयं यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु अहं त्वद्दासः शरणागतः करुणया मां रक्षस्व सर्वदा ॐ हनुमते नमः ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायु प्रचोदयात् ॐ हनुमते ऐं फट् स्वाहा हे पवनसुत त्वमेवागच्छ मम द्वारम् तव छायायां तमनाशयतु सर्वदुःखाक्षिणोतु गदाधर वीर तेजस्विन्पं दुष्टान् विनाशय स्वयं यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु अहं त्वद्दासः शरणागतः करुणया मां रक्षस्व सर्वदा ॐ हनुमते नमः ॐ रामदूताय विद्महे महाबलाय धीमहि
हे पवनसुत त्वमेवागच्छ मम द्वारम् तव छायायां तव नाशयतु सर्वदुःखाक्षिणोतु गदाधर वीर तेजस्विन्तं दुष्टान् विनाशय स्वयं यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु अहं त्वद्दासः शरणागतः करुणया मां रक्षस्व सर्वदा ॐ हनुमते नमः ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात् ॐ हनुमते ह्रीं फट् स्वाहा हे पवनसुत त्वमेवागच्छ मम द्वारम् तव छायायां तव नाशयतु सर्वदुःखाक्षिणोतु गदाधर वीर तेजस्विन्तं दुष्टान् विनाशय स्वयं यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु अहं त्वद्दासः शरणागतः करुणया मां रक्षस्व सर्वदा ॐ हनुमते नमः ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात् ॐ हनुमते ह्रीं फट् स्वाहा हे पवनसुत त्वमेवागच्छ मम द्वारम् तव छायायां तव नाशयतु सर्वदुःखाक्षिणोतु गदाधर वीर तेजस्विन्तं दुष्टान् विनाशय स्वयं यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु अहं त्वद्दासः शरणागतः करुणया मां रक्षस्व सर्वदा ॐ हनुमते नमः ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात् हम हनुमते ह्रीं फट् स्वाहा हे पवनसुत त्वमेवागच्छ मम द्वारम् तव छायायां तव नाशयतु सर्वदुःखाक्षिणोतु गदाधर वीर तेजस्विन्तं दुष्टान् विनाशय स्वयं यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु अहं त्वद्दासः शरणागतः करुणया मां रक्षस्व सर्वदा ॐ हनुमते नमः ॐ रामदूताय विद्महे महाबलाय धीमहि
त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु। अहं त्वत्दासः शरणागत करुणया मां रक्षस्व सर्वदा। ॐ हनुमते नमः। ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात्। ॐ हनुमते ह्रीं फट् स्वाहा। हे पवन सुत त्वमेवागच्छ मम द्वारम्। तव छायायां तमनाशयतु सर्वदुःखाक्षिणोतु। गदाधर वीर तेजस्विन् त्वं दुष्टान् विनाशय स्वयं। यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु। अहं त्वद्दासः शरणागत करुणया मां रक्षस्व सर्वदा। ॐ हनुमते नमः। ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात्। हम हनुमते ह्रीं फट् स्वाहा। हे पवन सुत त्वमेवागच्छ मम द्वारम्। तव छायायां तमनाशयतु सर्वदुःखाक्षिणोतु। गदाधर वीर तेजस्विन् तं दुष्टान् विनाशय स्वयं। यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु। अहं त्वद्दासः शरणागत करुणया मां रक्षस्व सर्वदा। ॐ हनुमते नमः। ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात्। ॐ हनुमते ह्रीं फट् स्वाहा। हे पवन सुत त्वमेवागच्छ मम द्वारम्। तव छायायां तमनाशयतु सर्वदुःखाक्षिणोतु। गदाधर वीर तेजस्विन् तं दुष्टान् विनाशय स्वयं। यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु। अहं त्वत्दासः शरणागत करुणया मां रक्षस्व सर्वदा। ॐ हनुमते नमः। ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात्। ॐ हनुमते ह्रीं फट् स्वाहा। हे पवन सुत त्वमेवागच्छ मम द्वारम्। तव छायायां तमनाश
सर्वे बन्धनानि छिन्नानि भवन्तु। अहं त्वद्दासः शरणागत करुणया मां रक्षस्व सर्वदा। ॐ हनुमते नमः। ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात्। हम हनुमते ऐं फट् स्वाहा। हे पवन सुत त्वमेव आगच्छ मम द्वारम्। तव छायायां तमनाशयतु सर्वदुःखाक्षिणोतु। गदाधर वीर तेजस्विन्तं दुष्टान् विनाशय स्वयं। यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु। अहं त्वद्दासः शरणागत करुणया मां रक्षस्व सर्वदा। ॐ हनुमते नमः। ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात्। ॐ हनुमते ऐं फट् स्वाहा। हे पवन सुत त्वमेव आगच्छ मम द्वारम्। तव छायायां तमनाशयतु सर्वदुःखाक्षिणोतु। गदाधर वीर तेजस्विन्तं दुष्टान् विनाशय स्वयं। यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु। अहं त्वद्दासः शरणागत करुणया मां रक्षस्व सर्वदा। ॐ हनुमते नमः। ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात्। ॐ हनुमते ऐं फट् स्वाहा। हे पवन सुत त्वमेव आगच्छ मम द्वारम्। तव छायायां तमनाशयतु सर्वदुःखाक्षिणोतु। गदाधर वीर तेजस्विन्तं दुष्टान् विनाशय स्वयं। यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु। अहं त्वद्दासः शरणागत करुणया मां रक्षस्व सर्वदा। ॐ हनुमते नमः। ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात्। हम हनुमते ऐं फट् स्वाहा। हे पवन सुत त्वमेव आगच्छ मम द्वारम्। तव छायायां तमनाशयतु सर्वदुःखाक्षिणोतु।
स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु। अहं त्वद्दासः शरणागतः करुणया मां रक्षस्व सर्वदा। ॐ हनुमते नमः। ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात्। ॐ हनुमते ह्रीं फट् स्वाहा। हे पवनसुत त्वमेवागच्छ मम द्वारम्। तव छायायां तमनाशयतु सर्वदुःखाच्छिनोतु। गदाधर वीर तेजस्विन्तं दुष्टान् विनाशय स्वयं। यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु। अहं त्वद्दासः शरणागतः करुणया मां रक्षस्व सर्वदा। ॐ हनुमते नमः। ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात्। ॐ हनुमते ह्रीं फट् स्वाहा। हे पवनसुत त्वमेवागच्छ मम द्वारम्। तव छायायां तमनाशयतु सर्वदुःखाक्षिणोतु। गदाधर वीर तेजस्विन्तं दुष्टान् विनाशय स्वयं। यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु। अहं त्वद्दासः शरणागतः करुणया मां रक्षस्व सर्वदा। ॐ हनुमते नमः। ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात्। हम हनुमते ह्रीं फट् स्वाहा। हे पवनसुत त्वमेवागच्छ मम द्वारम्। तव छायायां तमनाशयतु सर्वदुःखाक्षिणोतु। गदाधर वीर तेजस्विन्तं दुष्टान् विनाशय स्वयं। यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु। अहं त्वद्दासः शरणागतः करुणया मां रक्षस्व सर्वदा। ॐ हनुमते नमः। ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात्। ॐ हनुमते ह्रीं फट् स्वाहा। हे पवनसुत त्वमेवागच्छ मम द्वारम्। तव छायायां तमनाशयतु
स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु। अहं त्वत्दासः शरणागत करुणया मां रक्षस्व सर्वदा। ॐ हनुमते नमः। ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात्। ॐ हनुमते ह्रीं फट् स्वाहा। हे पवनसुत त्वमेवागच्छ मम द्वारम्। तव छायायां तमनाशयतु सर्वदुःखाक्षिणोतु। गदाधर वीर तेजस्विन् त्वं दुष्टान् विनाशय स्वयम्। यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु। अहं त्वद्दासः शरणागत करुणया मां रक्षस्व सर्वदा। ॐ हनुमते नमः। ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात्। हम हनुमते ह्रीं फट् स्वाहा। हे पवनसुत त्वमेवागच्छ मम द्वारम्। तव छायायां तमनाशयतु सर्वदुःखाक्षिणोतु। गदाधर वीर तेजस्विन् तं दुष्टान् विनाशय स्वयम्। यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु। अहं त्वद्दासः शरणागत करुणया मां रक्षस्व सर्वदा। ॐ हनुमते नमः। ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात्। ॐ हनुमते ह्रीं फट् स्वाहा। हे पवनसुत त्वमेवागच्छ मम द्वारम्। तव छायायां तमनाशयतु सर्वदुःखाक्षिणोतु। गदाधर वीर तेजस्विन् तं दुष्टान् विनाशय स्वयम्। यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु। अहं त्वद्दासः शरणागत करुणया मां रक्षस्व सर्वदा। ॐ हनुमते नमः। ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात्। ॐ हनुमते ह्रीं फट् स्वाहा। हे पवनसुत त्वमेवागच्छ मम द्वारम्। तव छायायां तमनाशयतु
स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु। अहं त्वद्दासः शरणागत करुणया मां रक्षस्व सर्वदा। ॐ हनुमते नमः। ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात्। हं हनुमते ऐं फट् स्वाहा। हे पवन सुत त्वमेव आगच्छ मम द्वारम्। तव छायायां तव नाशयतु सर्वदुःखाक्षिणोतु। गदाधर वीर तेजस्विन्तं दुष्टान् विनाशय स्वयं। यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु। अहं त्वद्दासः शरणागत करुणया मां रक्षस्व सर्वदा। ॐ हनुमते नमः। ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात्। ॐ हनुमते ऐं फट् स्वाहा। हे पवन सुत त्वमेव आगच्छ मम द्वारम्। तव छायायां तव नाशयतु सर्वदुःखाक्षिणोतु। गदाधर वीर तेजस्विन्तं दुष्टान् विनाशय स्वयं। यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु। अहं त्वद्दासः शरणागत करुणया मां रक्षस्व सर्वदा। ॐ हनुमते नमः। ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात्। ॐ हनुमते ऐं फट् स्वाहा। हे पवन सुत त्वमेव आगच्छ मम द्वारम्। तव छायायां तव नाशयतु सर्वदुःखाक्षिणोतु। गदाधर वीर तेजस्विन्तं दुष्टान् विनाशय स्वयं। यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु। अहं त्वद्दासः शरणागत करुणया मां रक्षस्व सर्वदा। ॐ हनुमते नमः। ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात्। हं हनुमते ऐं फट् स्वाहा। हे पवन सुत त्वमेव आगच्छ मम द्वारम्। तव छायायां तव नाशयतु
स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु। अहं त्वद्दासः शरणागतः करुणया मां रक्षस्व सर्वदा। ॐ हनुमते नमः। ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात्। ॐ हनुमते ह्रीं फट् स्वाहा। हे पवनसुत त्वमेवागच्छ मम द्वारम्। तव छायायां तमनाशयतु सर्वदुःखाच्छिनोतु। गदाधर वीर तेजस्विन्तं दुष्टान् विनाशय स्वयं। यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु। अहं त्वद्दासः शरणागतः करुणया मां रक्षस्व सर्वदा। ॐ हनुमते नमः। ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात्। ॐ हनुमते ह्रीं फट् स्वाहा। हे पवनसुत त्वमेवागच्छ मम द्वारम्। तव छायायां तमनाशयतु सर्वदुःखाक्षिणोतु। गदाधर वीर तेजस्विन्तं दुष्टान् विनाशय स्वयं। यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु। अहं त्वद्दासः शरणागतः करुणया मां रक्षस्व सर्वदा। ॐ हनुमते नमः। ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात्। हम हनुमते ह्रीं फट् स्वाहा। हे पवनसुत त्वमेवागच्छ मम द्वारम्। तव छायायां तमनाशयतु सर्वदुःखाक्षिणोतु। गदाधर वीर तेजस्विन्तं दुष्टान् विनाशय स्वयं। यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु। अहं त्वद्दासः शरणागतः करुणया मां रक्षस्व सर्वदा। ॐ हनुमते नमः। ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात्। ॐ हनुमते ह्रीं फट् स्वाहा। हे पवनसुत त्वमेवागच्छ मम द्वारम्। तव छायायां तमनाशयतु
स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु अहं त्वत्दासः शरणागत करुणया मां रक्षस्व सर्वदा ॐ हनुमते नमः ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात् ॐ हनुमते ह्रीं फट् स्वाहा हे पवनसुत त्वमेवागच्छ मम द्वारम् तव छायायां तमनाशयतु सर्वदुःखाक्षिणोतु गदाधर वीर तेजस्विन् दुष्टान् विनाशय स्वयं यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु अहं त्वद्दासः शरणागत करुणया मां रक्षस्व सर्वदा ॐ हनुमते नमः ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात् हम हनुमते ह्रीं फट् स्वाहा हे पवनसुत त्वमेवागच्छ मम द्वारम् तव छायायां तमनाशयतु सर्वदुःखाक्षिणोतु गदाधर वीर तेजस्विन् दुष्टान् विनाशय स्वयं यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु अहं त्वद्दासः शरणागत करुणया मां रक्षस्व सर्वदा ॐ हनुमते नमः ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात् ॐ हनुमते ह्रीं फट् स्वाहा हे पवनसुत त्वमेवागच्छ मम द्वारम् तव छायायां तमनाशयतु सर्वदुःखाक्षिणोतु गदाधर वीर तेजस्विन् दुष्टान् विनाशय स्वयं यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु अहं त्वद्दासः शरणागत करुणया मां रक्षस्व सर्वदा ॐ हनुमते नमः ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात् ॐ हनुमते ह्रीं फट् स्वाहा हे पवनसुत त्वमेवागच्छ मम द्वारम् तव छायायां तमनाशयतु
यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु। अहं त्वद्दासः शरणागत करुणया मां रक्षस्व सर्वदा। ॐ हनुमते नमः। ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायु प्रचोदयात्। हं हनुमते ऐं फट् स्वाहा। हे पवनसुत त्वमेव आगच्छ मम द्वारम्। तव छायायां तव नाशयतु सर्वदुःखाक्षिणोतु। गदाधर वीर तेजस्विन्तं दुष्टान् विनाशय स्वयं। यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु। अहं त्वद्दासः शरणागत करुणया मां रक्षस्व सर्वदा। ॐ हनुमते नमः। ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायु प्रचोदयात्। ॐ हनुमते ऐं फट् स्वाहा। हे पवनसुत त्वमेव आगच्छ मम द्वारम्। तव छायायां तव नाशयतु सर्वदुःखाक्षिणोतु। गदाधर वीर तेजस्विन्तं दुष्टान् विनाशय स्वयं। यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु। अहं त्वद्दासः शरणागत करुणया मां रक्षस्व सर्वदा। ॐ हनुमते नमः। ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायु प्रचोदयात्। ॐ हनुमते ऐं फट् स्वाहा। हे पवनसुत त्वमेव आगच्छ मम द्वारम्। तव छायायां तव नाशयतु सर्वदुःखाक्षिणोतु। गदाधर वीर तेजस्विन्तं दुष्टान् विनाशय स्वयं। यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु। अहं त्वद्दासः शरणागत करुणया मां रक्षस्व सर्वदा। ॐ हनुमते नमः। ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायु प्रचोदयात्। हं हनुमते ऐं फट् स्वाहा। हे पवनसुत त्वमेव आगच्छ मम द्वारम्। तव छायायां तव नाशयतु
त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु अहं त्वद्दासः शरणागतः करुणया मां रक्षस्व सर्वदा ॐ हनुमते नमः ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात् ॐ हनुमते ह्रीं फट् स्वाहा हे पवनसुत त्वमेवागच्छ मम द्वारम् तव छायायां तमनाशयतु सर्वदुःखाच्छिनोतु गदाधर वीर तेजस्विन्तं दुष्टान् विनाशय स्वयं यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु अहं त्वद्दासः शरणागतः करुणया मां रक्षस्व सर्वदा ॐ हनुमते नमः ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात् ॐ हनुमते ह्रीं फट् स्वाहा हे पवनसुत त्वमेवागच्छ मम द्वारम् तव छायायां तमनाशयतु सर्वदुःखाक्षिणोतु गदाधर वीर तेजस्विन्तं दुष्टान् विनाशय स्वयं यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु अहं त्वद्दासः शरणागतः करुणया मां रक्षस्व सर्वदा ॐ हनुमते नमः ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात् हम हनुमते ह्रीं फट् स्वाहा हे पवनसुत त्वमेवागच्छ मम द्वारम् तव छायायां तमनाशयतु सर्वदुःखाक्षिणोतु गदाधर वीर तेजस्विन्तं दुष्टान् विनाशय स्वयं यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु अहं त्वद्दासः शरणागतः करुणया मां रक्षस्व सर्वदा ॐ हनुमते नमः ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात् ॐ हनुमते ह्रीं फट् स्वाहा हे पवनसुत त्वमेवागच्छ मम द्वारम् तव छायायां तमनाशय
दुष्टान् विनाशय स्वयं यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु अहं त्वत्दासः शरणागत करुणया मां रक्षस्व सर्वदा ॐ हनुमते नमः ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात् ॐ हनुमते ह्रीं फट् स्वाहा हे पवन सुत त्वमेवागच्छ मम द्वारम् तव छायायां तमनाशयतु सर्वदुःखाक्षिणोतु गदाधर वीर तेजस्विन्पं दुष्टान् विनाशय स्वयं यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु अहं त्वद्दासः शरणागत करुणया मां रक्षस्व सर्वदा ॐ हनुमते नमः ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात् हम हनुमते ह्रीं फट् स्वाहा हे पवन सुत त्वमेवागच्छ मम द्वारम् तव छायायां तमनाशयतु सर्वदुःखाक्षिणोतु गदाधर वीर तेजस्विन्तं दुष्टान् विनाशय स्वयं यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु अहं त्वद्दासः शरणागत करुणया मां रक्षस्व सर्वदा ॐ हनुमते नमः ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात् ॐ हनुमते ह्रीं फट् स्वाहा हे पवन सुत त्वमेवागच्छ मम द्वारम् तव छायायां तमनाशयतु सर्वदुःखाक्षिणोतु गदाधर वीर तेजस्विन्तं दुष्टान् विनाशय स्वयं यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु अहं त्वत्दासः शरणागत करुणया मां रक्षस्व सर्वदा ॐ हनुमते नमः ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायुः प्रचोदयात्
त्वत् दासः शरणागत करुणया मा रक्षस्व सर्वदा। ॐ हनुमते नमः। ॐ रामदूताय विद्महे महाबलाय धीमहि तन्नो वायु प्रचोदयात्। हम हनुमते ऐं फट् स्वाहा। हे पवन सुत त्वमेव आगच्छ मम द्वारम्। तव छायायां तव नाशयतु सर्वदुःखाक्षिणोतु। गदाधर वीर तेजस्विन्तं दुष्टान् विनाशय स्वयं। यः त्वां स्मरति हृदि स्थाने तस्य सर्वे बन्धनानि छिन्नानि भवन्तु। अहं त्वत् दासः शरणं